मेरे चैनल पर आप सभी का फिर से स्वागत है। आज रविवार है। रविवार को हम सूर्य देव भगवान की पूजा अर्चना करते हैं। प्रिय भक्तों, हम आपको हर रविवार सूर्य देव भगवान के मंत्रों का जाप करवाते हैं। कहते हैं रविवार के दिन सूर्य देव भगवान के इस मंत्र के जाप से आपकी सभी मनोकामना पूर्ण होती है तथा आपके ऊपर अथाह धन की वर्षा होती है। आपके व्यापार और कारोबार में बढ़ोतरी होती है। सूर्यदेव भगवान की कृपा आप पर हमेशा बनी रहती है। तो चलिए जानते हैं सूर्यदेव भगवान का वो दिव्य शक्तिशाली मंत्र। उससे पहले यदि आपने मेरी इस वीडियो को लाइक नहीं किया तो लाइक कर दे और चैनल पर नए हैं तो चैनल को जल्दी से जल्दी सब्सक्राइब कर दे। प्रिय भक्तों, इस बात का खास ध्यान रखें कि मंत्र का जाप पूरे सच्चे मन से व श्रद्धापूर्वक करें तथा 108 बार करें, तभी आपको इसका लाभ मिलेगा, अन्यथा नहीं। मंत्र। गृहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दहतु मे रवि। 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 गृहाणामादिरादित्यो लोकलक्षणकारकः। विषमस्थानसम्भूतां पीडां दहतु मे रवि। गृहाणामादिरादित्यो लोकलक्षणकारकः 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 विषमस्थानसम्भूतां पीडां दहतु मे रवि।